पूर्व देवा हरि ओमेकंतायमे वक्रतुंडा धीमह तो दचोदया हरि ओं कायन्य विदमहे कन्याकुम च धीमहे तो गौरी प्रचोदया हरि ओम नारायणा विदमहे वासुदेवाय धीमहे तन्नो विष्णु प्रचोदयात् हरिः ओम् तत् पुरुषाय विदमहे महादेवाय धीमहि नैवेद्यं निवेद्यामि नैवेद्यार्थे आचमनीयम् जलम् समर्पयामि प्राणाय स्वाहा पानाय व्याना स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयम् आचमनीयम् जलम् समर्पयामि उत्रापूषणम् निवेदयामि सर्वोपचारभूषुद्यार्थे ताम् मूलपत्रम् समर्पयामि ऋतुकालोद्भवफलम् समर्पयामि

सुखम जमा जगने हे कश्याप श्यत्रायु खम मा जते वे पुत्रायु खन तन्नो अस्तुत्रायु खम मा भगवते विदेश्वराय नमो नमः भस्मो दक्षनानं समर्पयामि भस्मो दक्षनानं ते शुद्धो दक्षलिष्णानं समर्पयामि शुद्धांगाज्मनियम जलम् समर्पयामि भगवते विदेश्वराय नमो नमः ओम् मा शुद्धवालः सर्वशुद्धवालो मणिवालस्त आश्विनः शेतः शेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजा वा अवलिता रौद्रा नभोरूपाः पार्जन्याः

आत्मनीय जलम समर्पयामि भगवते विद्श्वराय नमो नमः आत्मनियम जलम समर्पयामि पञ्च नदयः सरस्वतीमपि अन्तिस्रोतसः सरस्वती तु पञ्चधासो देशे सरिता पञ्चामृतं मया नीतं पयोदधिकृतं समायुक्तं स्नानार्थं प्रतिजतां भगवते विद्देश्वराय नमो नमः मिलितपञ्चामृश्नानं समर्पयामि पञ्चामृश्नानान्ते शुद्धोदकजलस्नानं समर्पयामि शुद्धाङ्गात्मनीयं जलं समर्पयामि भगवते विद्देश्वराय नमो नमः ॐ मा पयः पृथिव्यां पय औषदेघुपयोद्व्यान्तरिक्षे पयो धाः पयस्वतीः प्रतिसहासान्तु मय जाम्मा भगवते विद्धेश्वराय नमो नमः बुद्धेश्वराय नमो नमः पयस्नानं समर्पयामि पयस्नानान्ते शुद्धो दगदलस्नानं समर्पयामि शुद्धाङ्गात्मनियं जलं शमरस्वयामि भगवते विद् विद्देश्वराय नमो नमः